अकारान्तं पुल्लिङ्गं नाम देव। देवः देवौ देवाः प्रथमा। देवं देवौ देवान् द्वितीया। देवेन देवाभ्यां देवैः तृतीया। देवाय देवाभ्यां देवेभ्यः चतुर्थी। देवात् देवाभ्यां देवेभ्यः पञ्चमी। देवस्य देवयोः देवानां षष्ठी। देवे देवयोः देवेषु सप्तमी। हे देव हे देवौ हे देवाः संबोधनम्। आता आपण वाचणार आहोत अकारांत तक्ता। अकारांत स्त्रीलिंगी माला ह्या शब्दाचा तक्ता। माला माले मालाः प्रथमा। मालाम माले मालाः द्वितीया। मालया मालाभ्याम मालाभिः तृतीया। मालायै मालाभ्याम मालाभ्यः चतुर्थी। मालायाः मालाभ्याम मालाभ्यः पञ्चमी। मालायाः मालयोः मालानां षष्ठी। मालायां मालयोः मालासु सप्तमी। हे माले हे मालाः संबोधन। अकारान्तं नपुसकलिङ्गं नाम वन। वनं वने वनानि प्रथमा। वनं वने वनानि द्वितीया। वनेन वनाभ्यां वनैः तृतीया। वनाय वनाभ्यां वनेभ्यः चतुर्थी। वनात् वनाभ्यां वनेभ्यः पञ्चमी। वनस्य वनयोः वनानां षष्ठी। वने वनयोः वनेषु सप्तमी। हे वन हे वने हे वनानि संबोधन। थैंक्स फॉर वॉचिंग। प्लीज लाइक शेयर कमेंट एंड सब्सक्राइब द चैनल।